ऋणमोचन् श्री श्रीगणेशाय नमः ॐ अस्य श्री ऋणमोचनमहागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्यऋषिः गणपतिर्देवता ऋणमोचनार्थे जपे विनियोगः ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरमेकदन्तम् एकब्रह्मसनातनम् एक एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पै पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैपूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पै धूम्रपुष्पैपूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभम् सर्वविघ्नहरं देवं नमामि ऋणमुक्तये यपठे स्तोत्रं प्रातःकाले सुचिर्नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति इति श्रीब्रह्माण्डपुराणे ऋणमोचनमहागणपतिस्तोत्रं सम्पूर्णम्